शिर्दिवासाय विद्महे सच्चिदानन्दाय धीमहि तन्नो साय प्रचोदयात् ओ सदा निम्भवृक्षस्य मूलाधिवासत् सुधाविणं तिक्तमप्यप्रियन्तम् तरुं कल्पवृक्षाधिकं साधयन्तं नमामीश्वरं सद्गुरुं सायिनाथम् ॐ साईनाथाय नमः ॐ लक्ष्मीनारायणाय नमः ॐ कृष्णरामशिमारुत्यादिरूपाय नमः ॐ श्रीशेषसायिने नमः ॐ गोदावरी गोदावरीतडिवासिने नमः ॐ भक्तहृदालयाय नमः ॐ सर्वहृद्वासिने नमः ॐ भूतवासाय नमः ॐ भूतभविष्यद्भाववर्जिताय नमः ॐ कालातीताय नमः ॐ कालाय नमः ॐ कालकालाय नमः ॐ कालदर्पदमनाय नमः ॐ मृत्युञ्जयाय नमः ॐ अमर्त्याय नमः ॐ मर्त्याभयप्रदाय नमः ॐ जीवाधाराय नमः ॐ सर्वाधाराय नमः ॐ भक्तावनसमर्थाय नमः ॐ भक्तावनप्रतिज्ञाय नमः ॐ अन्नवस्त्रदाय नमः ॐ आरोग्यक्षेमदाय नमः ॐ धनमाङ्गल्यप्रदाय नमः ॐ वृद्धिसिद्धिदाय नमः ॐ पुत्रमित्रकळत्रबन्धुदाय नमः ॐ योगक्षेमवहाय नमः ॐ माबत् बान्धवाय नमः ॐ मार्गबन्धवे नमः ॐ भुक्तिमुक्तिस्वर्गापवर्गदाय नमः ॐ प्रियाय नमः ॐ प्रीतिवर्धनाय नमः ॐ मन्दर्यामिणे नमः ॐ सच्चिदात्मने नमः ॐ नित्यानन्दाय नमः ॐ परमसुखदाय नमः ॐ परमेश्वराय नमः ॐ परब्रह्मणे नमः ॐ परमात्मने नमः ॐ ज्ञानस्वरूपिणे नमः ॐ जगत्पित्रे नमः ॐ भक्तानां मातृदातृपितामहाय नमः ॐ भक्ताभयप्रदाय नमः ॐ भक्तपराधीनाय नमः ॐ भक् नुग्रहकातराय नमः ॐ शरणागतवत्सलाय नमः ॐ भक्तिशक्तिप्रदाय नमः ॐ ज्ञानवैराग्यदाय नमः ॐ प्रेमप्रदाय नमः ॐ संशय हृदय पाप कर्म वासना क्षयकराय नमः ॐ हृदय ग्रंथि भेदकाय नमः ॐ कर्मध्वंसिने नमः ॐ शुद्ध शुद्धसत्त्वत्स्थिताय नमः ॐ गुणात्मने नमः ॐ अनन्दकल्याणगुणाय नमः ॐ अमितपराक्रमाय नमः ॐ जैने नमः ॐ दुर्दर्शाक्षोभ्याय नमः ॐ अपराजिताय नमः ॐ त्रिलोकेषु अविखतगदये नमः ॐ क्यरहिताय नमः ॐ सर्वशक्तिमूर्तये नमः ॐ सुरूपसुन्दराय नमः ॐ सुलोचनाय नमः ॐ बहुरूपविश्वमूर्तये नमः ॐ अरूप्यक्ताय नमः ॐ चिन्त्याय नमः ॐ सूक्ष्माय नमः ॐ सर्वान्दर्यामिणे नमः ॐ मनोवागतीताय नमः ॐ प्रेमममूर्तये नमः ॐ सुलभदुर्लभाय नमः सहाय सहायाय नमः ॐ दीनबन्धवे नमः ॐ सर्वभारभृते नमः ॐ मकर्मानेककर्मसुकर्मिणे नमः ॐ पुण्यश्रवणकीर्तनाय नमः ॐ तीर्थाय नमः ॐ वासुदेवाय नमः ॐ सदां गतये नमः ॐ सल्परायणाय नमः ॐ लोकनाथाय नमः ॐ पावनानखाय नमः मृदांशवे नमः ॐ भास्करप्रभाय नमः ॐ ब्रह्मचर्यतपश्चर्यादिसुहृदाय नमः ॐ सत्यधर्मपरायणाय नमः ॐ सिद्धेश्वराय नमः ॐ सिद्धसङ्कल्पाय नमः ॐ योगेश्वराय नमः ॐ भगवते नमः ॐ भक्तवत्सलाय नमः ॐ सत्पुरुषाय नमः ॐ पुरुषोत्तमाय नमः ॐ सत्यतत्त्वबोधकाय नमः कामादिषड्वैरिध्वंसिने नमः ॐ अभेदानन्दानुभवप्रदाय नमः ॐ समसर्वमदसम्मदाय नमः ॐ श्रीदक्षिणामूर्तये नमः ॐ वेङ्कटेशरमणाय नमः ॐ अद्भुदानन्दचर्याय नमः ॐ प्रपन्नार्तिहराय नमः ॐ संसारसर्वदुःखक्षयकराय नमः ॐ सर्ववित् सर्वतोन्मुखाय नमः ॐ सर्वान्तर्भिहिस्थिताय नमः सर्वमङ्गलकराय नमः ॐ सर्वाभीष्टप्रदाय सर्वा नमः ॐ समरससन्मार्गस्थापनाय नमः ॐ श्रीसमर्थसद्गुरुसायिनाथाय नमः